ओम मुनित्रयं नमस्कृत्य लुप्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र समासे तत्पुरुषसमासप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र पञ्चमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पञ्चमे पाठे तत्र पूरणगुणसुहितार्थसदव्ययतव्यसमानाधिकरणेन इति सूत्रमादाय अस्माभिः विमर्शः कृतः। तत्र सूत्रस्य अर्थः आदौ दृष्टः। पूर्णाद्यर्थैः सदादिभिश्च षष्ठी न समस्यते इति। ततः क्रमशः उदाहरणानि दृष्टानि। पूरणे तत्रोक्तं सतान् षष्ठः इति। ततः गुणे काकस्य कार्ष्ण्यं ब्राह्मणस्य शुक्लाः इति उदाहरणानि दृष्टानि। ब्राह्मणस्य शुक्लाः इत्यत्र असामर्थ्यं भवति, समासः कथं स्यात् इति चेत् तत्र उक्तं यदा प्रकरणादिनादन्ताः इति विशेष्यं ज्ञातं तदा इदम् उदाहरणं सम्भवति, सामर्थ्यं भवति इति तत्र उक्तम्। ततः तत्र अयं निषेधः अनित्यः वर्तते। कुतः? तदा शिष्यं समुज्ञा प्रमाणत्वात् इति निर्देशात्। तस्मात् अर्थगौरवं बुद्धिमान्द्यम् इत्यादीनि उदाहरणानि अपि सिद्ध्यन्ति इति उक्तम्। ततः सुहितार्थास्तृप्त्यर्थाः भवन्ति। अतः फलानां सुहितः इति यथा समासः न भवति तद्वत् फलानां तृप्तिः इत्यत्रापि समासः न भवति इति व्याख्यायाम् उक्तं। नाम तदर्थवाचकाः अन्येपि शब्दाः अत्र गृहीतुं शक्याः इति। ततः उक्तं तृतीया समासस्तु स्यादेव इति। स्वरे तु विशेषः भवति इत्युक्तम्। ततः सत् इत्यस्य उदाहरणानि दृष्टानि। सत् इति शत्रुशानचोः संज्ञा भवति। द्विजस्य कुर्वन् कुर्वाणः वा किङ्करः इति उदाहरणद्वयं दृष्टम्। अव्ययेन निषेधस्य उदाहरणं दृष्टं ब्राह्मणस्य कृत्वा। ततः पूर्वोत्तरसाहचर्यात् कृतव्ययमेव गृह्यते इति तत्र उक्तं। तेन तदुपरि इत्यादि सिद्धमिति रक्षितः। न रक्षताचार्यः तथा सिद्धान्तं प्रतिपादयति। अतः तस्य उपरि तदुपरि इत्यत्र निषेधः न सम्भवति, यतोहि उपरि इति अपि एकम् अव्ययम् अस्ति। ततः तत्र अग्रे तव्यतः उदाहरणं दृष्टं ब्राह्मणस्य कर्तव्यम् इति। ततः उक्तं तव्यता तु भवत्येव स्वकर्तव्यम् इति। स्वरे भेदः भवति इति। ततः समानाधिकरणेन निषेधस्य षष्ठीसमासस्य निषेधस्य उदाहरणं दृष्टं तक्षकस्य सर्पस्य इति। ततः विशेषणसमासस्त्विह बहुलग्रहणात् न इति उक्तं। नाम तत्सूत्रे बहुलग्रहणसामर्थ्यात्। तच्च सूत्रमग्रे पठिष्यति इत्युक्तमेव। ततः गोर्धेनोः इत्यादिषु पोटायुवदित्यादीनां विभक्त्यन्तरे चरितार्थानां परत्वादबाधकः षष्ठीसमासः प्राप्तः सः अपि अनेन वार्यते इति विशिष्टश्च कश्चन सिद्धान्तः श्रुतः। ततः अग्रिमं सूत्रं तेन च पूजायाम् इति अस्माभिः पठ्यमानं च वर्तते। अस्य अर्थः गते पाठे दृष्टः। यत् मतिबुद्धिपूजार्थेभ्यश्च इत्यनेन सूत्रेण विहितः यः क्तः नाम क्तप्रत्ययः तदन्तेन षष्ठी न समस्यते इति अर्थः दृष्टः।
गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थं दृष्टाः। न च निषेधसामर्थ्यादेव पोटा युवति इत्यादि समासोऽपि बाध्यतामिति वाच्यम्। षष्ठीसमासे गोर्धेनोरित्यादौ अन्यतरस्य पूर्वनिपातः पोटा युवति इत्यादि सिद्धे इत्यादि समासे तु गो युवादिशब्दस्य एव इति फलभेदस्य स्पष्टत्वात् समानाधिकरणेन निषेधश्चायं क्वाचित्क एव अन्यस्य पदार्थस्य इत्यर्थे अन्यपदार्थिति निर्देशात् तेन नीलोत्पलस्य गन्ध इत्यादि सिद्धः। तेन च पूजायाम् इति अत्र पूजाग्रहणं मतिबुद्धिपूजार्थेभ्यश्चेति सूत्रोपलक्षणं तदाह मतिबुद्धीति सूत्रेणेति। एतावत् पर्यन्तः भागः व्याख्यायाः गते पाठे अस्माभिः पठितः। मूले च एतावत् पर्यन्तं पठितम्। अयं च पञ्चमः पाठः तत्पुरुषप्रकरणस्य अस्माकं क्रमे प्रवृत्तः। मित्राणि, अधुना तत्पुरुषप्रकरणस्यास्य षष्ठः पाठः अस्माकं क्रमे अग्रे आरब्धो भवति। तत्र अग्रे अस्माभिः तेन च पूजायाम् इत्येतस्य उदाहरणानि द्रष्टव्यानि सन्ति। परन्तु मतिबुद्धिपूजार्थेभ्यश्च इति सूत्रेण यः क्तप्रत्ययः विहितः इत्युक्तं खलु, विधीयते, तदन्तेन षष्ठी न समस्यते इत्युक्तं खलु। अतः अधिकस्पष्टतासम्प्राप्त्यर्थम् अस्माभिः नूनमेव अत्र नाम मतिबुद्धिपूजार्थेभ्यश्च इत्यस्य सूत्रे विमर्शः कर्तव्यः। तत्र उच्यते मतिः इच्छा बुद्धिः ज्ञानं पूजा सत्कारः एतदर्थेभ्यः च धातुभ्यः वर्तमानार्थे क्तप्रत्ययः भवति इति तस्य अर्थः उच्यते। सम्यक्। एवम् अर्थः श्रुतश्चेत् अस्माकं प्रकृते सिद्धान्तज्ञाने किञ्चन सौकर्यं भविष्यति। अग्रे उदाहरणानां ज्ञाने तत्र सरलता भविष्यति। अस्तु, कथे राज्ञां मतो बुद्धः पूजितवेति, नाम एकेन वाक्येन एव तत्र उदाहरणानि उक्तानि मूले। राज्ञां मतः बुद्धः पूजितः वा, कथयति राज्ञा इष्यमाणः ज्ञायमानः पूज्यमानः इति क्रमेण अर्थः, नाम क्रमेण एतेषाम् एवम् अर्थाः भवन्ति इति। अग्रे कथयति मतिबुद्धिपूजार्थेभ्यश्च इति वर्तमाने क्तः, एतेन सूत्रेण वर्तमाने क्तप्रत्ययः भवति इति उक्तमेव। तस्य च वर्तमाने इति षष्ठी। इदं च सूत्रं पूर्वं पठितमस्ति अस्माभिः विभक्त्यर्थप्रकरणे। नन्वेवं सति राजपूजितः राजमतः राजबुद्धः इति कथं समासः इत्यत आह राजपूजित इत्यादौ इति मूले पश्यामः। राजपूजित इत्यादौ तु भूते क्तान्तेन सह तृतीयान्तस्य समासः। एवं खलु, तत्र तु भूते क्तप्रत्ययः वर्तते, सः च अत्र तद्विषये च अत्र निषेधः न उच्यमानः वर्तते वा न वा। तत्र निष्ठा इति सूत्रेण क्तप्रत्ययः भूते अस्ति, तद्विषये तु निषेधः अत्र न उच्यमानः वर्तते। अतः राजभिः पूजितः अथवा राज्ञा पूजितः राजपूजितः इति समासस्तु शक्यते एव। वर्तमाने यत्र क्तप्रत्ययः मतिबुद्धिपूजार्थेभ्यश्च इत्यनेन विहितः वर्तते तत्र तु नायं समासः इति अस्माभिः तत्र बुद्धौ स्थापनीयं भवति। समीचीनम् इति एतत् सूत्रगतः कश्चन विशेषः भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं भवति अधिकरणवाचिना च इति। अधिकरणवाचिना इति तृतीया विभक्तेः तत्र एकवचनस्य रूपं भवति।
पदं भवति, च इति अव्ययं भवति। तत्र अधिकरणं वक्ति इति अधिकरणवाची, सुप्यजातुर्णिस्ताच्छील्य अथवा भिन्नेन सूत्रेणापि यत्र णिनि प्रत्ययः शक्येत द्रष्टव्यम् अग्रे कृदन्तेषु ज्ञास्यते। णिनि प्रत्ययान्तता तु अस्ति इति तु निश्चयः अस्ति। अधिकरणवाचिन् इति शब्दः भवति। कोऽर्थः? अधिकरणं वक्ति इति अर्थः, एवं खलु। ततः अत्र सुबामन्त्रिते पराङ्गवत्स्वर इत्यतः सुप्, सः सुपा समासः तत्पुरुषः षष्ठी। तेन च पूजायाम् इत्यतः तेन न निर्धारण इत्यतः च न इति अनुवर्तते। व्याख्याता कथयति शेषपूर्णेन सूत्रं व्याचष्टे तेनेति। तेन षष्ठी न समस्यते, नाम अधिकरणवाचिना तेन षष्ठी न समस्यते इति तत्र सूत्रस्य अर्थः। तत्र अधिकरणवाची क्तप्रत्ययः अधिकरणवाचकः क्तप्रत्ययः कः केन च विधीयते तत्सर्वम् आचरेण अस्माभिः अत्र श्रोतव्यमस्ति। उदाहरणं व्याख्याता अपि कथयति इदमेषामासितं शयितं गतं भुक्तं वेति। एकेनैव वाक्येन बहूनि उदाहरणानि उक्तानि। इदमेषाम् आसितम्, इदमेषां गतम्, इदमेषां भुक्तम्, इदमेषाम् आसितम्। अत्र क्तप्रत्ययः अधिकरणार्थे वर्तते। इदमेषां गतम्, अत्रापि क्तप्रत्ययः अधिकरणार्थे वर्तते। इदमेषां भुक्तम्, अत्रापि क्तप्रत्ययः अधिकरणार्थे वर्तते। इदमेषाम् आसितं नाम एतत् तादृशं स्थानं यत्र एतैः उपविष्टं वर्तते। इदमेषां गतम्, एतत् तादृशं स्थानम् अथवा तादृशः मार्गविशेषः यत्र एतैः गतं वर्तते। इदमेषां भुक्तं नाम इदं तादृशं पात्रं यत्र एतैः भुक्तं वर्तते। अतः क्तप्रत्ययः अधिकरणार्थे अत्र वर्तते। अस्य च श्रवणम् अस्माभिः कारकेषु अपि कृतं। समीचीनं। केन भवति अयं प्रत्ययः? कथयति व्याख्याता तोऽधिकरणे च द्रव्यगतिप्रत्यपसानार्थेभ्यः इत्यधिकरणे क्तः अधिकरणवाचिनश्च इति षष्ठी। अधिकरणवाचिनश्च इति कारकप्रकरणे इदं पठितमासीत्। षष्ठीविधायकं सूत्रं किम्? अधिकरणवाचिनश्च। इदं तु प्रकृते यत् पठ्यमानं वर्तते अधिकरणवाचिना च इति षष्ठीसमासनिषेधविधायकं सूत्रं वर्तते खलु। अतः अत्र समासो न भवति इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अधुना अग्रिमं सूत्रं पश्यामः। अग्रे सूत्रं वर्तते कर्मणि च इति। कर्मणि इति सप्तमी विभक्तेः एकवचनं भवति। च इति अव्ययपदं भवति। सम्यक्। तदेव अत्रापि सुप्, सः, सुपा, समासः, षष्ठी, अपि च न निर्धारण इत्यतः न इत्यपि अनुवर्तते। व्याख्याता कथयति उभयप्राप्तौ कर्मणि इति या षष्ठी सा न समस्यते। व्याख्याता नैव इति तु मूले उक्तं। व्याख्याता किं कथयन्नस्ति? तेनेति निवृत्तं कर्मणि या षष्ठी सा न समस्यते इत्यर्थे अपां स्रष्टा इत्यादावपि निषेधसिद्धेः त्रिजगाभ्यां कर्तृति व्यर्थं स्यात्, किन्तु चकारः इति पर्यायः। कर्मणि इति सप्तम्येक एकवचनम् उच्चार्य या षष्ठी विहिता सा न समस्यते इत्यर्थः। फलितमाह उभयेत्यादिना उभयप्राप्तौ कर्मणि
तत्र कर्तृकर्मणोः कृति इति सूत्रसमनन्तरमेव अस्माभिः विभक्त्यर्थप्रकरणे उभयप्राप्तौ कर्मणि इति सूत्रं पठितमासीत्। प्रकृते च उभयप्राप्तौ कर्मणि इति सूत्रेण विहिता या षष्ठी सा न समस्यते इत्येव अर्थः कुतः आगतः इति व्याख्यात्रा तत्र युक्तिः प्रदर्शितैव। उदाह्रियते किम् आश्चर्य इति मूले उक्तं खलु आश्चर्यो गवान्दोहः अगोपेन इति। एवं खलु गवान्दोहः अगोपेन इति आश्चर्यः। सम्यक्। तर्हि उभयप्राप्तौ कर्मणि कर्तरि अपि कर्मणि अपि यत्र षष्ठी प्राप्ता भवति तत्र कर्मणि एव षष्ठी भवति, यत्र तत्रापि समासः षष्ठीसमासः न भवति। अतः गवान्दोहः एवं खलु अत्र कर्ता अगोपः, कर्म गावः, अतः तत्र दोहः इति कृदन्तत्वं भजते। अतः उभयत्रापि नाम गो अगोप इत्यत्र उभयत्रापि षष्ठी न भवतु इति उभयप्राप्तौ कर्मणि इत्यनेन कर्मणि षष्ठी विहिता। अत्र षष्ठीसमासः प्राप्यमाणः अस्ति। गवान्दोहः आश्चर्यः गोदोहः अगोपेन इत्येवं स्यात् यदि समासः स्यात्, सः समासः नेष्टः। अतः स च समासः कर्मणि च इत्यनेन वार्यते। कथयति यद्यप्यत्र कर्तृकर्मणोः कृति इत्येव कर्मणि षष्ठी न तु उभयप्राप्तौ कर्मणि इति सूत्रेण तस्य सूत्रस्य कर्मण्येव षष्ठी। एवं खलु न तु कर्तरीति नियमपरत्वात् तथापि नियमसूत्राणां विधिरूपेण निषेधरूपेण च द्वेधा प्रवृत्तेः स्वीकारान्न दोषः। शब्दानुशासनमित्यत्र तु वस्तुतः आचार्यस्य कर्तृत्वेऽपि शब्दानुशासनमिति महाभाष्ये उच्यते खलु अथ शब्दानुशासनम् एवं खलु तत्रापि तत्रत्यसमासविचारः अपि अत्र क्रियमाणः वर्तते। शब्दानुशासनमित्यत्र तु वस्तुतः आचार्यस्य कर्तृत्वेऽपि तस्य अनुपादानात् उभयप्राप्तौ इत्यस्य अप्रवृत्तेर्नायं निषेधः कृतोऽर्थप्रयोगे कालेऽधिकरणे इत्यतः प्रयोगे इत्यनुवृत्त्या कर्तृकर्मणोः उभयोः प्रयोगे एव तस्य प्रवृत्तेः। यद्वा शेषे विभाषा अविशेषेण विभाषेत्याश्रित्य उभयप्राप्तौ इति अभावपक्षे कर्तृकर्मणोः कृति इत्येव षष्ठ्याः प्राप्तेः नायं निषेधित्यलम् इति उद्ग्रन्थस्थाः केचन विषयाः अत्र उक्ताः वर्तन्ते। सम्यक् एतावान् विशेषः अस्मिन् सूत्रे भवति। अधुना वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं वर्तते त्र्यजकाभ्यां कर्तरि इति। तत्र पूर्वं श्रुतम् अस्माभिः सूत्रम्, अस्य अपवादः एकः पठितः आसीत् याजकादिभिश्च इति, परन्तु अधुना पठिष्यते। त्रिजकाभ्याम् इति तत्र तृतीया विभक्तेः द्विवचनान्तं भवति। कर्तरि इति तु सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। त्रिच च अकश्च त्रिजकं ताभ्यां त्रिजकाभ्यां कर्तरि कर्तरि इति सप्तम्यन्तं भवति। तदेव सः सुपा समासः कर्मणि षष्ठी न निर्धारण इत्यतः च न इति अनुवर्तन्ते। व्याख्याता किं कथयति कर्तरिति त्रिजकयोः एव विशेषणं श्रुतत्वात् कर्तृर्थे तयोः विधानात् इत्यर्थः। अग्रे न तु षष्ठ्याः षष्ठ्यास्त्रश्रवणं न भवति। तदाह कर्तृर्थत्रिजकाभ्यामिति सूत्रार्थः द्रष्टव्यः। कर्तृर्थत्रिजकाभ्यां षष्ठ्याः न समासः इत्युच्यते। एवं खलु
नाम कर्तृर्थे विहितः यः तृचु कर्तृर्थे च विहितः यः अका यः ऊ स्थाने भवति खलु तदन्ताभ्यां षष्ठ्याः नाम षष्ठ्यन्तस्य समासो न भवति इति भावः। अपान् स्रष्टा एवं खलु वज्रस्य भर्ता स्रष्टा इत्यत्र कथयति अणुतृच इति कर्तरि त्रिच वज्रस्य भर्ता इत्यत्रापि त्रिच प्रत्ययः वर्तते उभयत्रापि अणुतृच इत्यनेन त्रिच प्रत्ययः वर्तते कथयति कर्तृकर्मणोः कृते इति कर्मणि षष्ठी एवम् ओदनस्य पाचकः मूले अस्ति खलु ओदनस्य पाचकः व्याख्यातः कथयति ओदनस्य पाचक इत्यत्र पचेः कर्तृणुल् अकादेशः इति विशेषः अतः अत्रापि षष्ठी समासः प्राप्तः परन्तु त्रिजगाभ्यां कर्तृत्वेन निषेध उक्तः कर्तरि किम् इक्षूणां भक्षणम् इक्षुभक्षिका कथयति स्त्रियाङ्क्तिन् इत्यधिकारे धात्वर्थनिर्देशे णुल् इति धात्वर्थः नाम भावः तस्य निर्देशे इति कर्मणि षष्ठ्याः समासः कर्मणि च इति निषेधस्तु न कर्तुः प्रयोगे एव तत्प्रवृत्तेः एवं खलु अतः त्रिजगाभ्यां कर्तृत्वेन तु तत्र कर्तरि नाम कर्तृर्थत्रिजगाभ्यां षष्ठ्याः न समासः इत्युक्तं न तु कर्मार्थत्रिजगाभ्यां षष्ठ्याः न समासः इति तु नोक्तम् एवं खलु इक्षूणां भक्षणम् इक्षुभक्षिका भक्षिका इत्यत्र अक अस्ति खलु परन्तु इक्षूणाम् इति कर्तरि षष्ठी नास्ति कर्मणि षष्ठी अस्ति इति अतः अत्र समासनिषेधः न प्रवर्तते समासः भवत्येव इक्षुभक्षिका इति रूपं सिद्धं भवत्येव एवं खलु अग्रे कथयति कश्चन विशिष्टः विचारः उच्यमानः वर्तते ननु भुवः भर्ता भूभर्ता इत्यत्र निषेधः स्यात् एवं खलु केन त्रिजगाभ्यां कर्तृत्वेन कर्तृतृतीया भुवः भर्ता आम् त्रिच प्रत्ययः वर्तते तत्र भुवः भर्ता इति खलु उच्यते तत्र भर्ता इत्यत्र त्रिच प्रत्ययः कर्तृर्थे वर्तते अथ त्रिजगाभ्यां कर्तरि इति निषेधः प्रवर्तेत तद्विषये उच्यमानमस्ति कथयति न च भर्तृशब्दस्य याजकादौ पाठात् भवत्येव षष्ठी समासः इति न वक्तव्यं कुतः याजकादिभिश्च इत्यस्य प्रतिप्रसवार्थत्वादिति वाच्यम् एवं तर्हि वज्रस्य भर्ता इत्यत्रापि समासप्रसङ्गात् इत्यतः पत्यर्थेति मूले पत्यर्थभर्तृशब्दस्य तु याजकादित्वात् समासः पत्यर्थे यः भर्तृशब्दः तस्य तु याजकादित्वात् समासः भविष्यति पत्यर्थः यः नास्ति तत्र तु अयं निषेधः प्रवृत्तः भविष्यत्येव कथयति याजकादौ पत्यर्थकस्य एव भर्तृशब्दस्य ग्रहणं कुतः व्याख्यानात् ततः वज्रस्य भर्ता इत्यत्र याजकादिभिश्च इति समासो नेति भावः सम्यक् इति कश्चन विशेषः अत्र उक्तः ततः कथं तर्हि इति मूले उक्तं कथं तर्हि घटानां निर्मातुस्त्रिभुवनविधातुश्च कलहः इति एवं खलु घटानां निर्मातुः त्रिभुवनविधातुः त्रिभुवनस्य विधाता त्रिभुवनविधाता तस्य त्रिभुवनविधातुः अत्रापि कर्तरि त्रिच प्रत्ययः वर्तते खलु अत्र कुतः न त्रिजगाभ्यां कर्तरि इति प्रवर्तेत वा न वा व्याख्याता कथयति त्रयाणां भुवनानां समाहारः त्रिभुवनं तद्धितार्थोत्तरपदसमाहारे च इति द्विगुः अकारान्तोत्तरपदद्विगुः स्त्रियामिति तु न भवति कुतः पात्राद्यन्तस्य न इत्युक्तेः तच्च वार्तिकमन्त्रे पठिष्यते त्रिभुवनस्य विधाता
इति त्रिचः योगे कथं कर्मणि षष्ठ्याः समासः इत्याक्षेपः। एवं खलु। पूर्वम् अपां सृष्टा नाम त्रिजगाभ्यां कर्तरि इत्यस्य अपां सृष्टा वज्रस्य भर्ता आमां तत्र त्रिच् प्रत्ययः कर्तरि वर्तते। एवं खलु। ओदनस्य पाचकः इत्यत्र आक इति कर्तरि वर्तते। त्रिजगाभ्याम् इत्यनेन किमुच्यते? कर्तृर्थत्रिजगाभ्याम् एव षष्ठ्यां समासः। सम्यक्, अस्तु। कथं कर्मणि षष्ठ्याः समासः? यतोहि त्रिभुवनस्य विधाता इत्यत्र त्रिच कर्तृर्थे खलु विहितः वर्तते। परिहरति शेषषष्ठ्येति कथयति शेषषष्ठ्या समास इति कैयटः। नाम अत्र कर्मषष्ठी न, अत्र सम्बन्धषष्ठी अस्ति। सम्बन्धषष्ठ्याः विषये अपि अयं निषेधः न प्रवर्तते। अतः त्रिभुवनविधातुः इति प्रयोगः शक्यः कर्तुम् इत्युच्यते। कथयति प्रत्यासत्याकारकषष्ठ्या एव अयं निषेधः, न तु निषेधः इति बहुषु बहुवचनम् इति सूत्रे कैयटः आह। प्रत्यासत्याः नाम त्रिजगाभ्याम् इत्यस्य कारकषष्ठ्याः सामीप्यात् अथवा कारकषष्ठ्याः सम्बन्धात् वा कारकषष्ठ्याः एव अयं निषेधः भवति, न तु भवति इति बहुषु बहुवचनम् इति सूत्रे कैयटेन उक्तं वर्तते। अतः शेषषष्ठ्यास्तु अयं निषेधः नास्ति। कः? त्रिजगाभ्यां कर्तरि इति भावः। सम्यक्। आम्। अकेनेति व्याख्याता कथयति अकेनेति। कथं मूले इदम् आयातम्? नैव अहम् अग्रे गतवान् भ्रमवशात् व्याख्यायाम्। अग्रे अस्ति व्याख्यायां कर्तरि च इति सूत्रं मूले अपि अस्ति, तत् पठनीयम्। कर्तरि सप्तमी विभक्तेः एकवचनं भवति। च इति तु अव्ययपदं भवति। सम्यक्। कथयति कर्तरि इत्येतत् षष्ठीत्यनुवर्तते। अन्यत् अपि अनुवर्तते खलु। सुप् सः सुपा समासः तत्पुरुषः षष्ठी न। अपि च कथयति अकेन। अकेन न समासः। अकेन इत्यस्य अनुवृत्तिः कुतः व्याख्यात्रा वक्ष्यते। कथयति कर्तरि इत्येतत् षष्ठी इत्यनुवृत्ते अन्वेति। कर्तरि इति प्रकृते सूत्रं यत् षष्ठी इति आयाति अनुवृत्त्या तेन अनुवर्तते, तेन अस्य अन्वयः वर्तते, सम्बन्धः वर्तते इति भावः। तदाह कर्तरिषष्ठ्या इति मूले कर्तरिषष्ठ्या अकेन न समासः। नाम कर्तरिषष्ठी या विहिता तदन्तस्य पदस्य अकान्तेन पदेन सह समासो न भवति इति। अकेन इति अर्थः कुतः लब्धः? तद् कथयति त्रिजगाभ्यां त्रिज अकाभ्यां कर्तरि इत्यतस्तनुवृत्तेरिति भावः। नाम क्वचिदेकदेशोऽप्यनुवर्तते। नाम त्रिजगाभ्याम् इति सूत्रस्य एकदेशः अक इति तृतीया वचनान्ततया अत्र अनुवर्तते। अतः अयमर्थो लभ्यते इति। सम्यक्। ततः अस्तु, सूत्रार्थः ज्ञातः। अधुना तत्र उदाहरणं पश्यामः। भवतः शायिका इति कथयति स्त्रियाङ्क्तिनित्यधिकारे धात्वर्थनिर्देशे णुल् अग्रे पठिष्यते क्व कृदन्तेषु। एवं खलु। तस्य अकादेशः कस्मात् भवति? तत्र शीङ् इति धातुः, शीङ् इत्येतस्य शी इति अवशिष्यते, ततः णुल् भवति खलु। धातोः वृद्धिः आयादेशः शाय अक टाप् भवति, अपि च
प्रत्ययस्थातकात् पूर्वस्यादिदाप्यसुपः इत्यनेन सूत्रेण इत्थमपि भवति। अतः भवतः शायि नाम शायिका इति रूपं सिद्धं भवति। सम्यक्। अग्रे कथयति कर्तृकर्मणोः कृति इति कर्तरिषष्ठी। अत्र अकस्य कर्तृर्थकत्वाभावात् त्रिजगाभ्याम् इत्यस्य न प्राप्तिः, अतः इदं सूत्रम् आरभ्यते। अतः अत्र समासः न भवति। कथयति ननु पूर्वसूत्रे त्रिजगाभ्यां कर्तृ समस्तपदोपादानात् कथम् इह एकस्य एव अनुवृत्तिः न तु त्रिजः इत्यत आह नेः इति। मूले उक्तं नेः त्रिजनुवर्तते नाम अत्र त्रिज् नानुवर्तते तद्योग इति। मूले उक्तं तद्योगे कर्तुः अभिहितत्वेन कर्तृषष्ठ्याः अभावात्। नाम व्याख्याता सरलतया कथयति त्रिचः कर्तरि विहितत्वेन स्रष्टा कृष्णः इत्यादौ कर्तुः कृता अभिहिततया, यतोहि अनभिहिते इति अधिकारे एव षष्ठिविधानं खलु, तत्र कर्तरिषष्ठ्याः एव अप्रसक्त्या तत्समासनिषेधस्य शशशृङ्गेन कण्डूयनं न कर्तव्यम् इतिवत् असम्भवपराहतत्वादित्यर्थः। षष्ठी एव न तत्र नाम षष्ठी एव न तत्र प्राप्ता भवति भोः, तर्हि षष्ठीसमासोऽपि कथं क्व स्रष्टा कृष्णः इत्यादिषु। अतः तस्य समासस्य निषेधोऽपि कुतः वक्तव्यः। अतः शशशृङ्गस्य कण्डूयनवत् एतादृशः व्यर्थः यत्नः न चिन्त्यः न च कर्तव्यः इति अतीव रुचिकरशैल्या शास्त्रं प्रतिपादितं वर्तते। विद्वद्भिः शास्त्रस्य तत्त्वं प्रतिपादितं वर्तते। तच्च अवगन्तुम् अस्माभिः यत्नो विधेयः। सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीम् अग्रिमं तत्र सूत्रं वयं पठामः। तत्र अग्रे सूत्रं भवति। व्याख्याता कथयति, मूलेपि उच्यते नित्यं क्रीडाजीविकयोः इति। तत्र नित्यम् इति क्रियाविशेषणं भवति। द्वितीयान्तत्वं भजते, कर्मत्वं च। क्रीडाजीविकयोः, क्रीडा च जीविका च, क्रीडाजीविके तयोः, क्रीडाजीविकयोः इति तत्र सप्तमी विभक्तेः द्विवचनान्तम् इदं पदं भवति। समीचीनं। तत्र प्रकृतसूत्रं प्रति सुबामन्त्रिते प्राङ्वत्स्वरेत्यतः सुप्, सः सुपा समासः तत्पुरुषः षष्ठी, त्रिजगाभ्यां कर्तृत्यतः च अकेन इति एकदेशः अनुवर्तते तस्य सूत्रस्य। सूत्रार्थः मूले दृश्यते। एतयोः अर्थयोः नाम क्रीडाजीविकार्थयोः, क्रीडार्थे जीविकार्थे च इति भावः। नित्यं षष्ठी समस्यते, षष्ठी नित्यं समस्यते इति अत्र समासविधानम् उच्यमानं वर्तते। निषेधः नास्ति, विधानमस्ति। एवं खलु निषेधः एतावता सम्पन्नः पठितः अस्माभिः। नित्यं नाम अत्र विभाषा इति नास्ति, नित्यं नित्यतया समासः अपेक्षितः। उदाह्रियते उद्दालकपुष्पभञ्जिका इति। एवं खलु उद्दालकस्य पुष्पाणि, उद्दालकपुष्पाणां भञ्जनम् उद्दालकपुष्पभञ्जिका इति तत्र प्रयोगः उच्यते। व्याख्याता कथयति उद्दालकः श्लेष्मातकः वृक्षकविशेषः इति भावः। तस्य पुष्पाणि तेषां भञ्जनम् इति अश्वपदविग्रहः। एवं खलु
व्याख्याता न मूलेऽपि उच्यते उद्दालकपुष्पः क्रीडाविशेषस्य संज्ञा नाम एषा क्रीडाविशेषस्य संज्ञा वर्तते। यत्र उद्दालकपुष्पाणां भञ्जनं क्रियते तादृशी क्रीडा उद्दालकपुष्पभञ्जिका इति। संज्ञायाम् इति मूले उक्तं खलु संज्ञायाम् इति भावेन उमुल् अग्रे पठिष्यते कृदन्तेषु। कथयति स्त्रियाङ् तिन् इत्यधिकारे संज्ञायामिति भावेण उल् इत्यर्थः। अत्र कर्मणि षष्ठ्याः समासः। सम्यक् कर्मणि षष्ठी वर्तते उद्दालकपुष्पाणाम् इति तस्याः समासः भवति एवं खलु। अपि च क्रीडार्थः अत्र वर्तते क्रीडाविशेषस्य काचित् संज्ञा एषा वर्तते एवं खलु। अतः अयं समासः नित्यं भवति अत्र विकल्पः नास्ति। कथयति वस्तुतस्तु स्त्रियाङ् तिन् इत्यधिकारे धात्वर्थनिर्देशेण उल् इति भावे उल् इत्येव युक्तम् अग्रे पठिष्यते। संज्ञायाम् इति तु अधिकरणार्थमिति कृदन्ते वक्ष्यते। तथा सति उद्दालकपुष्पाणि भज्यन्ते यस्यां क्रीडायामिति विग्रहः कर्तव्यः स्यात् इति कश्चन इतोपि अनुसन्धानपरः विषयः व्याख्यात्रा उक्तः। इति तु क्रीडार्थे उदाहरणं दृष्टम्। इदानीं जीविकायां मूले उक्तं खलु जीविकायां कथयति उदाहरणं वक्ष्यते इत्यर्थः व्याख्याता। दन्तलेखकः इत्यस्ति एवं खलु। तत्र दन्तानां लेखनेन जीवति इति अश्वपदविग्रहः लिखेः कर्तरि णुल् एवं खलु। नाम दन्तकलाविशेषद्वारा जीविकां चालयति यः सः दन्तलेखकः इति अत्र जीविकार्थः गम्यमानः वर्तते। कर्तृणुल् कथयति अकादेशः जीविका समासगम्या समासेनैव जीविका अत्र गम्यते विग्रहेण अथवा वाक्येन जीविकार्थः न गम्यते इति भावः एवं खलु इत्यस्ति। कथयति ननु षष्ठी इति सूत्रेण एव अत्र षष्ठीसमाससिद्धेः किमर्थमिदमित्यतः आहा तत्रेति भोः अस्य अपेक्षा अस्त्येव तत्रेति तत्र क्रीडायां विकल्पे जीविकायां त्रिजगाभ्यां कर्तृति निषेधे प्राप्ते वचनं। कथयति तत्र तस्मिन् उदाहरणद्वये क्रीडाबोधकः उद्दालकपुष्पभञ्जिका इत्यत्र क्रीडाबोधके उद्दालकपुष्पभञ्जिका इत्यत्र विभाषाधिकारात् षष्ठीसमासविकल्पे प्राप्ते जीविकाबोधके तु दन्तलेखक इत्यत्र त्रिजगाभ्यां कर्तृति षष्ठीसमासनिषेधे प्राप्ते इदं सूत्रम् आरब्धव्यमिति भावः एवं खलु। अतः अस्य सूत्रस्य अपेक्षा अस्त्येव अतीव विचिन्त्य सूत्रकारेण सूत्रमिदम् उपन्यस्तं वर्तते इति भावः। सम्यक् इति षष्ठीसमासविधानस्य प्रायः तृतीयं सूत्रं पठितमिति चिन्तयामि। षष्ठी याजकादिभिश्च नित्यं क्रीडा जीविकयोः अग्रे अग्रिमं सूत्रम् अधुना पठनीयं वर्तते। इदानीं वयं द्वितीयाध्यायस्य द्वितीयपादस्य प्रथमं सूत्रम् अधुना पठिष्यामः। क्रमेण प्रक्रियाक्रमेण गच्छन् अस्ति ग्रन्थकारः। अतः कौमुद्यां सूत्रेषु इतस्ततः नाम अग्रे पृष्ठे तु भवत्येव एवं खलु। ततः व्याख्याता इङ्गितं करोति पूर्वापर मूले पश्यामश्चेत् क्षन्तव्यः पूर्वापराधरोत्तरमेकदेशिनैकाधिकरणे एकदेशी समासः तत्पुरुषे एकदेशी समासभेदविशेषः अयं पठिष्यते। तत्र पूर्वापराधरोत्तरम् इति समाहारद्वन्द्वात् प्रथमा एकवचनम् इति कथयति व्याख्याता। पूर्वञ्च परञ्च अधरञ्च उत्तरञ्च पूर्वापराधरोत्तरम् इति प्रथमं पदम्।
प्रथमाविभक्तेः एकवचनान्तम्। ततः द्वितीयं पदं भवति एकदेशिना। एकदेशः अस्य अस्ति इति एकदेशी, तेन एकदेशिना व्याख्याता कथयन् अस्ति एकदेशशब्दः अवयवे रूढः। अवयवी भवति खलु, यथा शरीरम् अस्ति अवयवी, तस्य एकदेशः अङ्गुलिः, अर्थात् शरीरे विद्यमानः यः कोऽपि भागः एकदेशशब्देन सम्बोधयितुं शक्यः। अतः स्पष्टतार्थं कथयति एकदेशशब्दोऽवयवे नाम एकदेशशब्दः अवयवे रूढः इति। अग्रे कथयति एकदेशः अस्य अस्ति इति एकदेशी अवयवी तेनेति लभ्यते। एवं खलु अवयवी एकदेशिन् शब्देन अत्र विवक्षितः वर्तते। एकदेशिना एकाधिकरणे एवं खलु तत्र एकञ्च तद् अधिकरणञ्च एकाधिकरणं, तस्मिन् एकाधिकरणे कर्मधारयः भवति, तद् एकम् अधिकरणम् एकाधिकरणं कथयति एकत्वविशिष्टद्रव्ये वर्तमानेन, सूत्रार्थं सरलतया कथयन् अस्ति एकत्वविशिष्टे द्रव्ये वर्तमानेन अवयविवाचकसुबन्तेन पूर्वापराधरोत्तरशब्दाः सुबन्ताः समस्यन्ते, सः तत्पुरुषः इत्यर्थः। एवं खलु सः तत्पुरुषसमासो भवति। एवं खलु फलितमाह अवयविना सह इत्यादिना सूत्रार्थः द्रष्टव्यः। अवयविना सह पूर्वादयः समस्यन्ते एकत्वसङ्ख्याविशिष्टश्चेदवयवी। उदाहरणे इतोपि स्फुटी भविष्यति विषयः। कथयति ननु पूर्वश्चासौ कायश्च इति कर्मधारयेण एव पूर्वकायः इत्यादि सिद्धं भक्त्या कायशब्दस्य, भक्त्या नाम विभागेन, भक्त्या कायशब्दस्य कायावयववाचित्वेन सामानाधिकरण्योपपत्तेः इत्यत आह षष्ठीसमासापवाद इति। षष्ठीसमासस्य अपवादः अस्ति भोः वयं कर्मधारयद्वारा तु अस्तु किमपि साध्यते भवतु नाम, परन्तु षष्ठीसमासः कथं पूर्वं कायस्य इति विग्रहे कथयति षष्ठीति सूत्रेण समासे सति षष्ठ्यन्तस्य समासविधौ प्रथमानिर्दिष्टत्वात् पूर्वनिपातः स्यात्, नाम कायपूर्वः इति अनिष्टप्रयोगः स्यात्, तन्निवृत्त्यर्थमिदं वचनमित्यर्थः। सम्यक् एकदेशी समासः, एकदेशी तत्पुरुषसमासः। विशिष्टा काचित् व्यवस्था अस्ति एषा, अतः सावधानं ज्ञेयः। कथयति पूर्वं कायस्य इति उदाह्रियते। पूर्व तत्र पूर्वसु कायङस् अथवा कायङस् पूर्वसु कथञ्चिदपि विग्रहः वक्तुं शक्यते। कथयति अत्र पूर्वं कायस्य इति विग्रहवाक्यम् अर्धम् इति गम्यं, नाम पूर्वं कायस्य नाम कायस्य अर्धभागः इति भावः। विशेष्याभिप्रायं नपुंसकत्वं क्व पूर्वं कायस्य नाम अर्धम् इति भावः, नाम विशेष्यं पुरस्कृत्य नपुंसकत्वमत्र प्रयुक्तं वर्तते। एवं खलु अथवा विशेष्य इत्यनेन प्रधानम् इत्यपि अर्थः गम्यते खलु, परन्तु विशेष्य नाम कायम् इति पूर्वमिति नपुंसकत्वं यदि प्रयुक्तं तर्हि विशेष्याभिप्रायं नपुंसकत्वम् इति यदि प्रयुक्तं तर्हि विशेष्यं नाम इदं विशेषणं स्यात् खलु पूर्वमिति, तर्हि विशेष्यं किं कायस्य पूर्वं क्षेत्रम् इति वा, अथवा
भागविशेषः इति एषा विवक्षा व्याख्यातुः स्याद्वा अथवा विशेष्यशब्दः अत्र प्रधानवाचकः अत्र स्वीकृतः स्याद्वा इति चिन्तनम् अत्र इतोपि कर्तव्यम्। अस्तु, कथयति तस्य परमाम्रेडितमिति निर्देशात् तस्य परम् आम्रेडितं निर्देशात् अवयववृत्तिदिक्शब्दयोगे पञ्चम्यभावात् षष्ठी नाम पञ्चमी न भवति, षष्ठी एव भवति। एवं खलु? अन्यथा पूर्वं कायात् तत्र अन्यारादितरते दिक्शब्दानां चतुर्पदाजाः युक्तेन पञ्चमी न भवति, परन्तु षष्ठी एव भवति। तस्य परम् आम्रेडितमिति निर्देशात् इति क्व अवयववृत्तिदिक्शब्दयोगे। अन्यविधार्थे तु पञ्चमी एव, परन्तु अवयववृत्तिदिक्शब्दयोगः यत्र वर्तते तत्र तु षष्ठी एव भवति। तस्य परमाम्रेडितमिति निर्देशात्। अयं च निर्देशः अस्माभिः पूर्वं पठितः वर्तते, कारकेषु पठितः क्वचिदिति स्मरामि। सम्यक् इत्यस्ति विशेषः। अग्रे पूर्वकाय इति कथयति। पूर्वशब्दस्य समासविधौ प्रथमानिर्दिष्टत्वात् पूर्वनिपातः। किं प्रथमान्तमस्ति? प्रकृतसूत्रे पूर्वापराधरोत्तरम् इति प्रथमान्तम् अस्ति। तेन कस्य निर्देशः क्रियमाणः वर्तते? पूर्वशब्दस्य, अतः तस्य पूर्वनिपातः भवति। अतः पूर्वकायः इति सिद्धं भवति। अन्यथा कायपूर्वः इति किमपि अनिष्टं रूपं भवति स्म। कथयति पर्वल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति पुंस्त्वमिति भावः। कायशब्दः पुंसि यत्र स्वीकृतः वर्तते, अतः पुंसि एव समस्तपदमिदमपि भवति। पर्वल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति अचिरेण अत्रैव पठिष्यते अग्रे तत्पुरुषसमासप्रकरणे। कथयति यत्र उत्सर्गापवादौ महाविभाषया विकल्प्येते तत्र अपवादेन मुक्ते पुनः उत्सर्गः न प्रवर्तते इति पारे मध्ये षष्ठ्या वा इत्यत्र उक्तं। ततश्च एकदेशीसमासाभावे षष्ठीसमासो न भवति इति। एवं खलु? अतः षष्ठीसमासः विपक्षे भवति इति तु नैव शङ्क्यं। तद् युक्त्या तस्य निवृत्तिः क्रियते। सम्यक्। अग्रे उदाहरणं प्रस्तौति अपरकाय इति। अपरङ्कायस्य इति विग्रहः। अधरकायः, उत्तरकायः, नाम अन्येऽपि शब्दाः ये अवशिष्टाः तेषामपि उदाहरणानि कथयति। अधरङ्कायस्य, उत्तरङ्कायस्य एवं विग्रहः ज्ञेयः। अग्रे कथयति एकदेशिना किमिति। एकदेशः अस्य अस्ति इति। अवयविना इति अर्थः खलु तत्र उक्तः। कथयति एकद्रव्यवाचिना पूर्वादयः समस्यन्ते इत्येव अस्तु इत्यर्थः। तत्र एकदेशिना इति कुतः उच्यते? पूर्वन्नाभेः कायस्य। एकदेशिना किं? पूर्वं नाभेः कायस्य। कथयति अत्र नाभेः इति पूर्वशब्दे अन्वेति। दिग्योगे पञ्चमी। नाभ्यपेक्षया यत् पूर्वम् अर्धं तत् कायावयवभूतम् इत्यर्थः। अत्र नाभिशब्दस्य नाभ्यपेक्षया पूर्वांशे अन्वयः। अत्र पूर्वांशस्य नाभिः अवधिरेव, न तु अवयवी। नाभिः अवयवी न भवति। अतः नाभिशब्देन पूर्वशब्दस्य समासः न भवति इति भावः। एवं खलु? इदानीम् एकाधिकरणे किम् इति अन्यत् प्रत्युदाहरणं प्रस्तुतम्। एकाधिकरणे इति कुतः उच्यते? पूर्वश्छात्राणाम् इति कथयति। अत्र छात्रशब्दः छात्रसमुदायपरः। उद्भूतावयवसमुदायापेक्षं बहुवचनम्। अवयवावयविभावसम्बन्धे षष्ठी। छात्रसमुदायस्य पूर्वम् अर्धमित्यर्थः। अत्र छात्रसमुदायस्य एकत्वे अपि उद्भूतावयवकतया बहुत्वाद् एकत्वसङ्ख्यावैशिष्ट्याभावान्न समासः इति भावः। एकाधिकरणत्वं नास्ति, बहूनि अधिकरणानि सन्ति इति भावः। सम्यक् इत्यपि अत्र बुद्धौ स्थापनीयं। ननु अग्रे केचन विचाराः सन्ति।
ननु अह्नां मध्यं मध्याह्न इत्यत्र कथमेकदेशी समासः? मध्यशब्दस्य पूर्वादिषु अनन्तर्भावात् इत्यतः आह सर्वोऽप्येकदेश इति कथयति। सर्वोऽप्येकदेशः अह्ना समस्यते। एतद् वार्तिकं वा अथवा क्वथ्यं वचनमिति द्रष्टव्यं। कथयति पूर्वादिभिन्नः अपि इत्यर्थः। सर्वः अपि नाम पूर्वादिभिन्नः अपि। अत्र ज्ञापकं दास्यते, अग्रे ज्ञापकं वक्ष्यते। सर्वोऽप्येकदेशः अह्ना समस्यते। ज्ञापकात् मूले उक्तं खलु सङ्ख्याविसाय पूर्वस्यां ह्नस्यां हन्नन्यतरस्यां ङम् इति सूत्रं पूर्वं पठितं खलु अस्माभिः। तज्ज्ञापकपरात् कथं तज्ज्ञापकं भवति? तत्र तस्मिन् सूत्रे सूत्रकारेण साय अहन् इत्यनयोः समासः कृतः वर्तते। साय अहन् इत्र समासं कृत्वा अह्नादेशः यः अस्ति सः आदेशः सायपूर्वकतया उक्तः वर्तते। नाम पूर्वपदं साय इति स्यात्, तर्हि तथा चेत् तत्र समासः तु अस्ति एव वा न वा? तर्हि सः समासः कथं नाम समासः ध्वनितः तेन सायपूर्वकत्वं समासात् विना आगन्तुं न शक्नोति वा न वा इति विशेषः अस्ति। अतः ज्ञायते सर्वोऽपि एकदेशः अह्ना समस्यते इति। अस्तु, अत्र व्याख्याता किञ्चित् इतोपि कथयन् अस्ति। तत्पुरुषस्य इति अहस्सर्वैकदेशसङ्ख्यातपुण्याच्च रात्रेः इति च प्रकृते अह्नोन्न एतेभ्यः इति एकदेशवाचकात् परस्य अहन् शब्दस्य अह्नादेशः विधीयते। अग्रे पठिष्यते विस्तरेण। अहन् शब्दस्य विषये शब्दाधिकारे चापि अस्माभिः पठितं। कथयति ततश्च अह्नः साय इति विग्रहे अवयववृत्तिवाचिना अहन् शब्देन षष्ठ्यन्तेन अवयववृत्तिसायशब्दस्य तत्पुरुषसमासे सति प्रथमानिर्दिष्टत्वात् सायशब्दस्य पूर्वनिपाते सति एकदेशवृत्तिसायशब्दात् परस्य अहन् शब्दस्य अह्नादेशे रात्राह्नाः पुंसिति पुंस्ते सायाह्निति भवति। एवं खलु? तस्मात् सप्तम्येकवचने परे सङ्ख्याविसाय पूर्वस्याह्नस्याहन्नन्यतरस्याम् इति साय इत्यादिसूत्रेण सायशब्दपूर्वकस्य अहन् शब्दस्य अह्नादेशविकल्पः उक्तः। सायाह्नि सायाह्नि सायाह्ने इत्युदाहरणं शब्दाधिकारप्रकरणे अस्माभिः पठितानि इमानि उदाहरणानि। तत्र अह्नः साय इति विग्रहे यदि सायशब्दस्य पूर्वाद्यप्रविष्टत्वात् अहन् शब्देन समासो न स्यात् तदा षष्ठी इति सूत्रेण अहन् शब्दस्य षष्ठ्यन्तस्य सायशब्देन समासे सति षष्ठ्यन्तस्य एव समासशास्त्रे प्रथमानिर्दिष्टत्वात् पूर्वनिपाते सति सायशब्दात् परस्य अह्नशब्दस्य अह्नादेशविधानं निर्विषयं स्यात्। एवं खलु? अतः सर्वोऽप्येकदेशः अह्ना समस्यते इति विज्ञायते इत्यर्थः। एवं खलु? इति सिद्धान्तः सूत्रकारस्य व्यवहारेण एव ज्ञातः भवति इति कश्चन विशेषः अत्र उच्यमानः अस्ति। सचायं विशेषः तदेव पूर्वं एतद् पठितं खलु। सङ्ख्याविसाय इत्यादि सूत्रम् अस्माभिः शब्दाधिकारे पठितमस्ति। अतः प्रकृते अस्य विचारस्य अवगमने महान् क्लेशः न स्यात् इति चिन्त्यते। नावगम्यते तर्हि पुनः पुनः पठनीयम् इत्येव शरणम्। मध्याह्नः सायाह्नः कथयति अह्नो मध्यमिति विग्रहे अयं समासः। कः समासः? एकदेशी समासः। सर्वोऽप्येकदेशः अह्ना समस्यते इति।
राजाः सखिभ्यश्टचिति टच् अह्नोऽह्न एतेभ्येति अह्नादेशः सायाह्न इति अह्नः सायः अह्नः इति षष्ठी अस्ति तत्र अह्नः साय इति विग्रहः मध्याह्नवत् एवं खलु अग्रे केचन इतोपि विचाराः उच्यन्ते ननु सर्वोऽप्येकदेशः कालेन समस्यते इत्युक्तम् संख्याविसाय इति सूत्रे अहन् शब्दस्य एव उपात्ततया तदितरकालवाचिना सर्वस्य एकदेशस्य समासज्ञापनानुपपत्तेः इत्यत आह ज्ञापकस्य इति ज्ञापकस्य सामान्यापेक्षत्वात् नाम ज्ञापकं सामान्यतया उच्यते तस्य अन्यत्रापि प्रवृत्तिः भवति इति भावः तर्हि अहन् शब्देन सह सायशब्दस्य एकदेशीयसमासं सिद्धवत् कृत्य सायशब्दात् अहन् शब्दोपादानात् सर्वेणापि अव्यविवृत्तिकालवाचिना सर्वस्य एकदेशस्य समासः ज्ञाप्यते ज्ञापकस्य सामान्यापेक्षत्वात् न तु अहन् शब्देन सायशब्दस्य एव पूर्वादि अप्रविष्टत्वेपि समासो ज्ञाप्यते इति भावः नाम अन्येपि तत्र रात्र्यादयः कालवाचकाः शब्दाः अपि गृहीतुं शक्याः तेन मध्यरात्रः उपारताः पश्चिमरात्रगोचराः इत्यादि सिद्धमित्याहुः इति मूले उक्तं खलु कथयति मध्यरात्रः रात्रेः मध्यम् इत्यर्थः एवं खलु रात्रान्हाः पुंसि इत्यनेन तत्र पुंस्त्वं भवति टच् प्रत्ययः अपि भवति एवं खलु अहसङ्ख्या किं राजाः सखिभ्यश्टच् इति परन्तु रात्र्यन्तात् टच् प्रत्ययः केन पुण्याच्च रात्रेः अहसङ्ख्या देशसङ्ख्यात् पुण्याच्च रात्रेः सूत्रं विस्म्रियमाणमस्ति तद् मध्यरात्रः तदेव अहस्रवैकदेशसङ्ख्यातपुण्याच्च रात्रेः एतेन समासान्तः अच् प्रत्ययः भवति अतः मध्यरात्रः इति प्रयोगः सिद्धः भवति बहुधा अत्र संशयं प्राप्नुवन्ति जनाः मध्यरात्रि इति प्रयोक्तव्यं वा मध्ये रात्रम् इति प्रयोक्तव्यं वा कथम् इति चेत् मध्यरात्रः कथं विग्रहः कथं रात्रेः मध्यमिति उक्तमेव खलु पश्चिमरात्रेति पश्चिमरात्रगोचरः कथयति रात्रेः पश्चिमम् इति विग्रहः अहस्सर्वैकदेशसङ्ख्यादि अच् समासः व्याख्यात्रापि उच्यमानमस्ति खलु अहस्सर्वैकदेशसङ्ख्यातपुण्याच्च रात्रेः इति अच् समासान्तः अच् प्रत्ययो भवति इति भावः एवं खलु इति कश्चन विशेषः अत्र उक्तः इदानीं तत्र अग्रिमं सूत्रं पठनीयम् अस्ति अग्रे सूत्रं वर्तते अर्धन्नपुंसकम् इति एकदेशीयसमासस्य सूत्रम् अस्माभिः पठितं पूर्वापराधरोत्तरम् एकदेशीयनैकाधिकरणे इति अग्रे अर्धन्नपुंसकम् इति सूत्रं पठ्यमानं वर्तते अर्थम् इति प्रथमाविभक्तेः एकवचनान्तं भवति नपुंसकम् इत्यपि प्रथमाविभक्तेः एकवचनान्तं भवति तत्र कथयति न अत्र किं किम् अनुवर्तते इति आदौ तत्र बुद्धिः कर्तव्या तदेव प्रकृते सुबामन्त्रितवराङ्गवत्स्वरे इत्यतः सुप सः सुप विभाषा तत्पुरुषः प्राकडारासमासः इत्यतः समासः पूर्वापराधरोत्तरमेकदेशीनैकाधिकरणे इत्यतः एकाधिकरणे क्षन्तव्यः एकाधिकरणे एकदेशिना इति च अनुवर्तते सम्यक् अन्ये के विशेषाः अत्र उच्यमानाः सन्ति तान् सर्वानपि विशेषान् वयम् अग्रिमे पाठे पठिष्यामः अद्यतनपाठः तावत् अत्रैव उपसंह्रियते मङ्गलं कुर्मः मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते एवञ्च
तत्पुरुषसमासप्रकरणस्यास्य अस्माकं क्रमे एषः षष्ठः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।